वाग्देवमहे कविन् कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्वन्नोतिभिस्सीदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामविद्रीवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानाम् हयग्रीवमुपास्मये। आचम्य ॐ केशवाय स्वाहा नारायणाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः हृदयाय पुरुषोत्तमाय नमः दोक्षाय नमः नारसिंहाय नमः हस्ताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः। तिष्ठन्तु बोधपिशाचाः एते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे। ओं भूः मम यजमानस्य उपात्त समस्त दुर्दक्षय द्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वरपीठ्यध्ये शुभे शोभने मूर्ते श्री महाविष्णुग्ने प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे वेदवराह कल्पे वैवस्वतोन्मन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे दक्षिणखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्य प्रदेशे कृष्णागोदावर्योर्मध्यदेशे समस्ताङ्गायिधावरण नित्याम्नाय परिवारदेवता सहित श्री महाकामेश्वराङ्गणया श्री महाकामेश्वरी अम्बा महाश्री चक्रनगर साम्राज्ञी राजराजेश्वरी प्रताप भारती ललिता त्रिपुरसुंदरी पंचायती देवता निवासस्थले समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चांद्रमानना श्री क्रोधि नाम संवत्सरे दक्षिणायने शरदृतु आश्वीजमासे कृष्णपक्षे चतुर्दश्यां सायंकाल अमावास्यातिथौ शुभवासरे बृहस्पतिवासरे शुभनक्षत्रे शुभयोगे शुभकरणे विशेषण विशिष्टायां शुभतिथौ श्रीमान् कौण्डिन्यगोत्रः श्रीमान कौण्डिन्यगोत्रः रविशंकर शर्मा विधेयः धर्मपत्नी समेतः सकुटुंबस्य श्रीमतः कौण्डिन्यगोत्रोद्भवस्य रविशंकर शर्मा विधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य सोमेश्वर शास्त्रीनामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवास नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य वेंकटसत्य श्रीराम सुब्रह्मण्य शास्त्री नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य सत्यवीर वेंकट फणिराज श्रीहर्ष नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य हरिदसगोत्रोद्भवस्य वेंकटरत्न फणिप्रवीण नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य सैंडल्यगोत्रोद्भवस्य वेंकटसूर्याराव नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य निरंजन कुमार नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य सैंडल्यगोत्रोद्भवस्य रामकृष्णाराव नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य सैंडल्यगोत्रोद्भवस्य क्रांतिकिरण शर्मा नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य श्रीवत्सगोत्रोद्भवस्य उदयशंकर नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य श्रीवत्सगोत्रोद्भवस्य रविशंकर नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य भास्कर सुब्रह्मण्य शर्मा नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य सुब्रह्मण्यं नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य सुब्रह्मण्य श्रीनिवास नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य सत्यनारायण नामधेयस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य सत्यनारायण नामधेयस्य सकुटुंबस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य वेंकट सीताराम सत्य सूर्य नाग नरसिंह पवन कुमार नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य हरिदसगोत्रोद्भवस्य वेंकट सत्य नाग श्रीनिवास शास्त्री नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य कुचसगोत्रोद्भवस्य चंद्रशेखर नामधेयस्य धर्मपत्नी समेतस्य सकुटुंबस्य अस्य यजमानस्य
वेंकट रविकुमार नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रवती श्रीलक्ष्मी नामवत्याः सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य अंजनी जगन्नाथराम नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रोद्भवस्य संदीप शास्त्री नामधेयस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रोद्भवस्य विनायकशास्त्री नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य श्रीवत्सगोत्रोद्भवस्य वेंकटरमण नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रोद्भवस्य कृष्ण पवन कुमार नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य स्कंदसगोत्रोद्भवस्य वीरवराह सत्यनारायण नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य कौशिकसगोत्रोद्भवस्य श्रीराम नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य रामकृष्ण नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य कौशिकसगोत्रोद्भवस्य सुब्रह्मण्य युगंधर नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य कौशिकसगोत्रोद्भवस्य वेंकट सूर्यनारायणमूर्ति नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य कौशिकसगोत्रोद्भवस्य आदिशेष श्रीनिवास गिरिधर शर्मा नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य वीरभद्रम नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रवती रामलक्ष्मी नामवत्याः सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य वेंकटेश्वर नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य काश्यपसगोत्रोद्भवस्य मदन मोहन राव नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य काश्यपसगोत्रोद्भवस्य श्रवण कुमार नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य वेंकट शैशगिरी नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य श्रीवत्सगोत्रोद्भवस्य श्रीनिवास फणि नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य शिवसगोत्रोद्भवस्य नटराज नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य नागलसगोत्रोद्भवस्य वेंकटेश्वर नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रोद्भवस्य दक्षिणामूर्तिशास्त्री नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य वल्लीनाथ नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य काश्यपसगोत्रोद्भवस्य रत्नाकर नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य वेंकट सीतारामेश्वर शर्मा नामधेयस्य सकुटुम्बस्य अस्य यजमानस्य काश्यपसगोत्रोद्भवस्य आदित्य श्रीहर्ष नामधेयस्य सकुटुम्बस्य अस्य यजमानस्य शाण्डिसगोत्रोद्भवस्य वेंकट वीर शर्मा नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रोद्भवस्य नाग वेंकटेश्वर नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य परशुराम नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य अक्षन्द्रगोत्रोद्भवस्य पुरुषोत्तम मंदाडि नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य वादूरसगोत्रोद्भवस्य वेंकट लक्ष्मी नारायण नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य पैडिपल्लिसगोत्रोद्भवस्य सुब्बाराव नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य पालवेल्लिसगोत्रोद्भवस्य सुरेश जंतूर नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य शिवकुमार शर्मा नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य आत्रेयसगोत्रोद्भवस्य मोहन टाटा नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य पुलिपागसगोत्रोद्भवस्य सुरेंद्र रेड्डी नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य अस्य यजमानस्य हरितसगोत्रोद्भवस्य प्रदीप कुमार नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य मम यजमानस्य अस्माकं सहकुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म काम मोक्ष चतुर्विध पुरुषार्थ फलसिद्ध्यर्थं मम यजमानस्य गृहे अलक्ष्मी निर्गमनद्वारा स्थिरलक्ष्मी निवाससिद्ध्यर्थं संपूर्ण आरोग्य ऐश्वर्य सिद्ध्यर्थं श्री महालक्ष्मी उद्देश्य श्री महालक्ष्मी प्रीत्यर्थं
दीपावली अमावास्या पुण्यदिवसे सायं संध्या समये श्री कमलालय मंत्र श्री दुर्गा मंत्र संपुटित श्री सूक्त पारायणं यथाशक्ति करिष्ये। तथंगत्वेन कलशाराधनं करिष्ये। आदौ निर्विघ्नपरिसमाप्तिं श्री महागणपति यथाशक्ति ध्यानं करिष्ये। कलशस्य मुखे विष्णुः कंठे रुद्रसमाश्रितः मूले तत्र सिद्धो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षोदसागराः सर्वे सप्तद्वीपाः वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो अथर्वणः अङ्गैः सहिताः सर्वे कलशामुसमाश्रिताः। आकलशेषु धावति पवित्रे परिशिच्यते उग्धैर्यज्ञेषु वर्धते आपो वायुकं सर्वं विश्वाभूतान्यापः प्राणाव आपः पशवापो अन्नमापो अमृतमापः सम्राडापो विराडापो स्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापो सर्वा देवता आपो भूर्भुवस्वरापो ओं गंगे च यमुने चैव कृष्णे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याताः पञ्चगंगा प्रकीर्तिताः। ब्रह्माण्डोदरतीर्थानि करैः स्पृष्टानि ते रवे तेन सत्येन मे देवतीर्थं देहि दिवाकरा करोमीति अंगुसमुद्रया सूर्यमण्डलतीर्थाकर्ष्या। ओम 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 भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अनेन कलशोदकेन एवम् आत्मानं पूजाद्रव्याणि सर्वतश्च प्रोक्ष्य सुमुखस्यैकदन्तस्य कपिलो गणपतिः लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः वक्रतुण्डस्वरूपकर्मो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि ह्यः पठेषु शृणुयादपि विद्यारम्भे विवाहे प्रवेशे मुक्तमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमहागणाधिपतये नमः। ओं श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद। अथ पारायण प्रारंभः। अस्य श्री महालक्ष्मी महामंत्रस्य दक्ष प्रजापति ऋषिः गायत्री छन्दः श्री महालक्ष्मी देवता श्री महालक्ष्मी प्रसाद अष्टैश्वर्य प्राप्ति द्वारा मनोवाक्काय सिद्ध्यर्थे जपे विनियोगः। श्रीं ह्रीं श्रीं कमले श्रीं ह्रीं श्रीं अष्टाभ्यां श्रीं ह्रीं श्रीं कमलालये श्रीं ह्रीं श्रीं तर्जनीभ्यां महालक्ष्मी श्रीं ह्रीं कनिष्ठिका श्रीं ह्रीं श्रीं ह्रीं श्रीं कमले शिरसे स्वाहा। ध्यानं वंदे लक्ष्मीं वरशशिमयीं शुद्धजामुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मे दधानाम् आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्थाम्। लं पृथ्वी तत्त्वात्मिकायै भगवत्यै ओं श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूत्यै महालक्ष्मी ओं लं पृथ्वी तत्त्वात्मिकायै भगवत्यै यदि गन्धं समर्पयामि गन्धं परिकल्पयामि। ओं श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूत्यै महालक्ष्मी ओं हम आकाशतत्त्वात्मिकायै भगवत्यै इति पुष्पं परिकल्पयामि। ओं श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूत्यै महालक्ष्मी ओं यं वायुतत्त्वात्मिकायै भगवत्यै इति धूपं परिकल्पयामि। ओं श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूत्यै महालक्ष्मी ओं रं वायुतत्त्वात्मिकायै दीपं परिकल्पयामि। ओं श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूत्यै महालक्ष्मी ओं तत्त्वात्मिकायै भगवती इति नैवेद्यं परिकल्पयामि। ओं श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूत्यै महालक्ष्मी ओं सं सर्वतत्त्वात्मिकायै भगवती सर्वोपचारपूजां परिकल्पयामि।
ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां दधासि। ओम ऐं हिरण्यवर्णां हरिणीं सुवर्णरथस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। ऐं ओं दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओम ह्रीं ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं। ह्रीं ओं दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओम श्रीं अश्वपूर्वां रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मादेवीर्जुषतां। श्रीं ओं दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओम क्लीं कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेसितां पद्मवर्णां तामिहोपह्वये श्रियं। क्लीं ओं दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओम वद वद चंद्रां प्रभासां यशसाज्ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां तां मुने वद वद ओं दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओं वाग्वादिनी आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। वाग्वादिनी ओं दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओम ऐं उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। ऐं ओं दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओम सौः क्षुप्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निरद मे गृहात्। सौः ओम दारिद्र्यदुःखभयहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तिः स्मृता मतिमतीव शुभां ददासि। ओम हंसः गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं। हंसः
स्वाहा ओम दारिद्र्यदुःखभयारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओम आं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य महिश्रीः श्रयतां यशः आं ॐ दारिद्र्यदुःखभयहारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ ह्रीं कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीं ह्रीं ॐ दारिद्र्यदुःखभयारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ क्रों आपः सृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निज देवीं मातरं श्रियं वासे मे कुले क्रों ॐ दारिद्र्यदुःखभयहारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभां ददासि ओं क्लीं आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः क्लीं ॐ दारिद्र्यदुःखभयहारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ श्रीं आर्द्रां ह्यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः श्रीं ॐ दारिद्र्यदुःखभयारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ हुं ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देहिं पुरुषानहं हुं ॐ दारिद्र्यदुःखभयहारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ स्वाहा यशुचिः प्रयतो भूत्वा जुहुयादाज्यमन्मों श्रियः पञ्चदशत्यं च श्रीकामः सततं जपेत् स्वाहा ॐ दारिद्र्यदुःखभयहारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ ऐं ह्रीं श्रीं क्लीं वद वाग्वादिनी ऐं सौः हंसः आं ह्रीं क्रों क्लीं श्रीं हुं स्वाहा स्वाहा हुं श्रीं क्लीं क्रों ह्रीं आं हंसः सौः ऐं वाग्वादिनी वद क्लीं श्रीं ह्रीं ऐं ॐ दारिद्र्यदुःखभयहारिणीकात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ॐ महालक्ष्मी नमः
ఇది అనులోమ క్రమం అండి. ఇప్పుడు విలోమ క్రమం. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం ఓం మహాలక్ష్మీ నమః. దుర్గే స్మృతా హరసి భీతిమశేష జంతో స్వస్థై స్మృతా మతిమతీవ శుభాం దదాసి. ఓం ఐం హ్రీం శ్రీం క్లీం వదవద వాగ్వాదిని ఐం సౌః హంసః. ఆం హ్రీం క్రోం క్లీం శ్రీం ಹುಂ ಸ್ವಹ ಸ್ವಹ ಹುಂ ಶ್ರೀಂ ಕ್ಲೀಂ ಕ್ರೋಂ ಹ್ರೀಂ ಆಂ ಹಂಸಃ ಸೌಃ ಐಂ ವಾಗ್ವಾದಿನಿ ವದವದ ಕ್ಲೀಂ ಶ್ರೀಂ ಹ್ರೀಂ ಐಂ ಓಂ दारिद्र्य दुख परिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्यै स्मृता मतिमतीव शुभां ददासि. ओं स्वाहा. यः शुचिः प्रियतो भूत्वा जुहुयादाज्यमह्नों श्रियः पञ्चदशच्च श्रीकामः सततं जपेत स्वाहा. ओं दारिद्र्यदुःखपरिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि. ओं हुं तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देहिं पुरुषाणां. हुं ओं दारिद्र्यदुःखपरिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि. ओं श्रीं आर्द्रां ह्यक्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह. श्रीं ओं दारिद्र्यदुःखपरिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि. ओं क्लीं आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह. क्लीं ओं दारिद्र्यदुःखपरिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि. ओं ओं आपः सृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासये मे कुले. क्रों ओं दारिद्र्यदुःखपरिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि. ओं ह्रीं कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासये मे कुले मातरं पद्ममालिनीं. ह्रीं ओं दारिद्र्यदुःखपरिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि. ओं आं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य महिश्रीः श्रियतां यशः. आं ओं दारिद्र्यदुःखपरिहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः. ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः.
दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ हंसः गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपप्पये श्रियं हंसः ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ सौः क्षुप्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निरद मे गृहात् सौः ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ ऐं उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे ऐं ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ वाग्वादिनी आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः वाग्वादिनी ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ वद वद चन्द्रां प्रभासां यशसाज्ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे वद वद ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ क्लीं कांसोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सितां पद्मवर्णां तामिहोपप्पये श्रीं क्लीं ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ श्रीं अश्वपूर्वां रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं उपहै श्रीर्मादेवीर्जुषतां श्रीं ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ ह्रीं तां नावहजातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहं ह्रीं ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ॐ ऐं हिरण्यवर्णां हरिणीं सुवर्णरथस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ऐं ॐ दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः ఇది విలోమంగా అయిందండి. ఇప్పుడు మళ్ళీ అనులోమంగా ఇంకొకసారి చేయాలి.
ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं ऐं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ऐं ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं ह्रीं तामावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं ह्रीं ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं श्रीं अश्वपूर्वां रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मादेवीर्जुषतां श्रीं ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं क्लीं कांसोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सितां पद्मवर्णां तामिहोपप्पयेष्टिं क्लीं ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं वद वद चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे वद वद ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं वाग्वादिनी आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदुन्दुमायान्तरायाश्च बाह्या अलक्ष्मीः वाग्वादिनी ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं ऐं उपैतुमां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे ऐं ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं सौः क्षुत्तिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्मे गृहात् सौः ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं हंसः गन्धद्वारां दुरादर्शिनीं ईश्वरीं सर्वभूतानां श्रीं हंसः ओं दारिद्र्यदुःखपरिहारिणी कात्वदन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि ओं आं मनसः काममाकुतिं वाचः
సత్యమసీమహి పశూనాం రూపమన్నస్య మహిశ్రీः శ్రేయతాం యశః दारिद्र्यदुःखपरिहारिणीकात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभां ददासि ओं ह्रीं कर्धमेन प्रजाभूता मयि सम्भवकर्धमा श्रियं वासे मे कुले मातरं पद्ममालिनीं हरीं ओं दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभां ददासि ओं क्रों आपहश्रुजन्तुस्निग्धानि चिक्लितवसमे गृहेण च देवीं मातरं श्रियं वासे मे कुले क्रों ओं दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभां ददासि ओं क्रीं आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः क्लीं ओं दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभां ददासि ओं श्रीं आर्द्रां ह्यकर्णीं यष्टिं सुवर्णां हें मालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः श्रीं ओं दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभां ददासि ओं हुं तामावह जातवेदो लक्ष्मीमनपगामिनी ऐं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वां विन्देहं पुरुषानहं हुं ओं दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभां ददासि ओं स्वाहा यस्शुचिः प्रेतो भूत्वा जुहुयादाज्यमनोः श्रियः पञ्चदशत्यञ्च श्रीकामः सततं जपेत स्वाहा ओं दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभां ददासि ओं ऐं ह्रीं श्रीं क्लीं वद वाग्वादिनी ऐं सौः हंसः आं ह्रीं क्रों क्लीं श्रीं हुं स्वाहा स्वाहा हुं श्रीं क्लीं क्रों ह्रीं आं हंसः सौः ऐं वाग्वादिनी वद क्लीं श्रीं ह्रीं ऐं ओं दारिद्र्यदुःखपरिहारिणीकात्मधन्या सर्वोपकारकरणाय सदार्धचित्ता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः అనులోమ విలోమ మళ్ళీ అనులోమ అండి. ఇది ఒక పారాయణ పూర్తయినట్టు. ఇలాంటివి కొన్ని పారాయణం చేస్తాం. ఇది సర్వం శ్రీ మహాలక్ష్మి పాదారవిందార్పణమస్తు.